श्रीहनुमत्स्तोत्रम् विनियोगः। ॐ अस्य श्रीहनुमत्सहस्रनाम स्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्रीहनुमान् महारुद्रो देवता, ह्रीं श्रीं ह्रौं ह्रां बीजं, श्रीं इति शक्तिः, किलि किलि बुबुकारेण इति कीलकं, लङ्काविध्वंसनेति कवचं, मम सर्वोपद्रवशान्त्यर्थे मम सर्वकार्यसिद्ध्यर्थे जपे विनियोगः। अथ हृदयादि षडङ्गन्यासः। ॐ ऐं ह्रीं हनुमते रामदूताय हृदयाय नमः। ॐ लङ्काविध्वंसनाय शिरसे स्वाहा। ॐ अञ्जनीगर्भसम्भूताय शिखायै वषट्। ॐ शाकिनी डाकिनी विध्वंसनाय कवचाय हुम्। ॐ किलि किलि बुबुकारेण विभीषणाय हनुमद्देवताय नेत्रत्रयाय वौषट्। ॐ ह्रीं श्रीं ह्रौं ह्रां हुं फट् स्वाहा अस्त्राय फट्। ध्यानम्। प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनं सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतं गोस्पदीकृतवारीशं पुच्छमस्तकमीश्वरं ज्ञानमुद्रां च बिभ्राणं सर्वालङ्कारभूषितं वामहस्तसमाकृष्ट दशास्याननमण्डलम् उद्यद्दक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। हनुमान् श्रीप्रदो वायु पुत्रो रुद्रो नयोजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी शीताशोकविनाशनः शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् दिव्यो विश्वहेतुर्नराश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरो रविः विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाह्यजः अञ्जनासूनुरव्यग्रो ग्रामस्यान्तो धराधरः भूर्भुवः स्वर्महर्लोको जनो लोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मप्रतिष्ठाता रामेष्टा फाल्गुनप्रियः गोस्पदीकृतवारीशः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अच्छघ्नो रामदूतश्च शाकिनी जीविताहरः बुभूकारः तारातिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुः प्रांशुश्च विश्वकर्ता जगद्गुरुः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगश्रितो हरिः श्रीशो गरुणस्मयभञ्जकः पार्थध्वजो वायुपुत्रः सितपुच्छोमितप्रभः ब्रह्मपुच्छः परब्रह्म पुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्मतिः सद्गतिर्भुक्ति मुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः उदधिक्रमणो देवः। वालिबन्धनकृद् विश्वजेता विश्वप्रतिष्ठितः। लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः। भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः। श्रीरामरूपः कृष्णस्तु लङ्काप्रसादभञ्जनः। कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वभावनः। विश्वभोक्ताधमारघ्नो ब्रह्मचारी जितेन्द्रियः। ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलाहतराक्षसः। समीरतनुजो वीरो वीरमारो जयप्रदः। जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितिरोमाथ रामभक्तिविधायकः। ध्याताध्येयो जगत्साक्षी चेता चैतन्यविग्रहः। ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः। विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः। सिद्धः सिद्धाश्रयः कालः कालभक्षकपूजितः। लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः। चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः। कपिलः कपिशः पुण्य रातिर्द्वादशराशिकः। सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। रामध्यायी हृषीकेशो विष्णुभक्तो जटीबली। देवारिदर्पः होता धाता कर्ता जगत्प्रभुः। नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः। निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः। हनूमाश्च दुराराध्यस्तपः साध्यो महेश्वरः। जानकी घनशोकोत्थ तापहर्ता पराशरः। वाङ्मयः सद्सद्रूपः कारणं प्रकृतेः परः। भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः। पुच्छबद्धो यातु धानो यातु धानरिपुप्रियः। छायापहारी भूतेशो लोकेशः सद्गतिप्रदः। प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः। क्रोधहर्ता तापहर्ता भक्ताभयवरप्रदः। भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः। अग्निर्विभावशुर्भास्वान् यमो निर्ऋतिरेव च। वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः। रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः। राहुः केतुर्मरुद्दाता दाता हर्ता समीरजः। मस्कीकृतदेवारिर्दैत्यारिर्मधुसूदनः। कामः कपिः कामपालः कपिलो विश्वजीवनः। भागीरथे पदाम्भोजः सेतुबन्धविशारदः। स्वाहा स्वधाहभिः कव्यं हव्यवाहः प्रकाशकः। स्वप्रकाशो महावीरो मधुरोमितविक्रमः। उड्डीनोड्डीन गतिमान् सद्गतिः पुरुषोत्तमः। जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तरः। विपाप्मा निष्कलङ्कोऽथ महान् महदङ्कृतिः। खं वायुः पृथिवी चापो वह्निर्दिक्काल एकलः। क्षेत्रज्ञः क्षेत्रपालश्च पल्लवीकृतसागरः। हिरण्मयः पुराणश्च खेचरो भूचरो मनुः। हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः। वेदान्तवेद्य उद्गीथो वेदाङ्गो वेदपारगः। प्रतिग्रामस्थितः सद्यः स्फूर्तिदाता गुणाकरः। नक्षत्रमाली भूतात्मा सुरभिकल्पपादपः। चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमः। पुण्यश्लोकः पुरारातिः मतिमान् सर्वरीपतिः। किल्किलारावसन्त्रस्त भूतप्रेतपिशाचकः। तृणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान्। अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः। नादरूपं परं ब्रह्म। ब्रह्म ब्रह्म पुरातनः। एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः। ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः। तमोहर्ता निरालम्बो निराकारो गुणाकरः। गुणाश्रयो गुणमयो बृहत्कायो बृहद्यसाः। बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनः। बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः। बृहद्गलो बृहत्कायो बृहत्पुच्छो बृहत्करः। बृहद्गतिर्बृहत्सेवो बृहल्लोकफलप्रदः। बृहद्भक्तिर्बृहद्वाञ्छा फलतो बृहदीश्वरः। बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः। देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः। सप्तपातालगामी च मलयाचलसंश्रयः। उत्तरासा स्थितः श्रीशो दिव्यौषधिवसः खगः। शाखामृगः कपीन्द्रोऽथ पुराणः प्राणचञ्चुरः। चतुरो ब्राह्मणो योगी योगिगम्यः परोवरः। अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः। अपराजितो जितारातिः सदानन्दन्दयिषिता। गोपालो गोपतिर्योद्धा कलिस्फालः परात्परः। मनोवेगी सदा योगी संसारभयनाशनः। तत्त्वदाताथ तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः। शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगद्रथः। प्रलयोमितमायश्च मायातीतो विमत्सरः। मायानिर्जितरक्षाश्च मायानिर्मितविष्टपः। मायाश्रयश्च निर्लेपो मायानिवर्तकः सुखी। सुखी सुखप्रदो नागो महेशकृतसंस्तवः। महेश्वरः सत्यसन्धः शर्वः कलिपावनः। रसो रसज्ञः सन्मानो रूपं चक्षुः श्रुतिरवः। घ्राणं गन्धः स्पर्शनं च स्पर्शो हिङ्कारमानगः। नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः। गिरिशो गिरिजाकान्तो दुरावासा कविरङ्गिराः। भृगुर्वसिष्ठश्च वनो नारदस्तुम्बुरुर्हरः। विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः। याजको यजमानश्च पावकः पितरस्तथा। श्रद्धा बुद्धिः क्षमा तन्द्रा मन्त्रो मन्त्रयितासुरः। राजेन्द्रो भूपतिरूढो माली संसारसारथिः। नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः। गणपः केशवो भ्राता पिता माताथ मारुतिः। सहस्रमूर्धा सहस्रास्यः सहस्राक्षः सहस्रपात्। कामजित् कामदहनः कामः काम्यफलप्रदः। मुद्रोपहारी रक्षोघ्नः क्षितिभारहरो बलः। नखदंष्ट्रायुधो विष्णु भक्तो भक्ताभयप्रदः। दर्पः दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान्। महानिधिर्महाभागो महाभर्गो महर्धिदः। महाकारो महायोगी महातेजा महाद्युतिः। महाकर्मा महानादो महामन्त्रो महामतिः। महासमो महोदारो महादेवात्मको विभुः। रुद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः। अम्भोधिलङ्घनः सिद्धः सत्यधर्मा प्रमोदनः। जितामित्रो जयः सोमो विजयो वायुवाहनः। जीवो धाता सहस्रांशुर्मुकुन्दो भूरि दक्षिणः। सिद्धार्थः सिद्धिदः सिद्धः सङ्कल्पः सिद्धिहेतुकः। सप्तपातालचरणः सप्तर्षिगणवन्दितः। सप्ताब्धिलङ्घनो वीरः सप्तदीपोरुमण्डलः। सप्ताङ्गराज्यसुखदः सप्तमातृनिसेवितः। सप्तलोकैकमकुटः सप्तहोत्रः स्वराश्रयः। सप्तसामोपगीतश्च सप्तपातालसंश्रयः। सप्तछन्दो निधिः सप्त छन्दः सप्तजनाश्रयः। मेधादः कीर्तिदः शोकः हारी दौर्भाग्यनाशनः। सर्ववस्य करो गर्भ दोषः पुत्रपौत्रदः। प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखः बन्धमोक्षदः। नवद्वारपुराधारो नवद्वारनिकेतनः। नरनारायणस्तुत्यो नवनाथ महेश्वरः। मेखले कवचे खड्गे भ्राजिष्णुर्जिष्णुसारथिः। बहुयोजन विस्तीर्ण पुच्छः पुच्छहतासुरः। दुष्टहन्ता नियमिता पिशाचग्रहसातनः। बालग्रह विनाशे च धर्मनेता कृपाकरः। उग्रकृत्यश्चोग्रवेग उग्रनेत्रः शतक्रतुः। शतमन्युस्तुतः स्तुत्यः स्तुतिः स्तोता महाबलः। समग्रगुणशाली च व्यग्रो रक्षो विनाशनः। रक्षोऽग्निदावो ब्रह्मेशः श्रीधरो भक्तवत्सलः। मेघनाथो मेघरूपो मेघवृष्टिनिवारणः। मेघजीवनहेतुश्च मेघश्यामः परात्मकः। समीरतनयो धाता तत्त्वविद्याविशारदः। अमोघो मोघवृष्टिश्च भीष्टदो निष्टनाशनः। अर्थो नर्थापहारे च समर्थो रामसेवकः। अर्थे धन्यो सुरारातिः पुण्डरीकाक्षात्मभूः। सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः। अचलोद्धारको नित्यः सेतुकृद्रामसारथिः। आनन्दः परमानन्दो मत्स्यः कूर्मो निधीशयः। वराहो नारसिंहश्च वामनो जमदग्निजः। रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः। नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः। कर्माध्यक्षः सुरारामो विश्रामो जगतीपतिः। जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः। सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः। नखदारितरक्षश्च नखयुद्धविशारदः। कुशलः सुधनः शेषो वासुकिस्तक्षकस्तथा। स्वर्णो वर्णो बलाढ्यश्च पुरुजेता घनासनः। कैवल्यदीपः कैवल्यो गरुणः पन्नगो गुरुः। किली किली रावः ताराति गर्वः पर्वतभेदनः। वज्राङ्गो वज्रवक्त्रश्च भक्तवज्रनिवारकः। नखायुधो मणिग्रीवो ज्वालामाली च भास्करः। प्रौढप्रतापस्तपनो भक्ततापनिवारकः। शरणं जीवनं भोक्ता नानाचेष्टोऽथ चञ्चलः। स्वस्थस्त्वस्वास्थ्यः दुःख शातनः पवनात्मजः। पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः। मेघनादरिपुर्मेघ नादसंहृतराक्षसः। क्षरोक्षरो विनीतात्मा वानरेशः सताङ्गतिः। श्रीकण्ठः श्रुतिकण्ठश्च सहायः सहनायकः। अस्थूलस्त्वननुर्भर्गो देवसंसृतिनाशनः। अध्यात्मविद्यासारश्चाप्यध्यात्मकुशलः सुधीः। अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः। सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः। अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवः श्रुतिः। भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। मैनाकबन्दितः सूक्ष्म दर्शनो विजयो जयः। क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः। कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः। लम्बोष्टकुण्डली चित्र माली योगविदाम्बरः। विपश्चित्कविरानन्द विग्रहो नल्पनाशनः। फाल्गुनी शूनुरव्यग्रो योगात्मा योगतत्परः। योगविद्योगकर्ता च योगयोनिर्दिगम्बरः। अकारादेक्षकारान्त वर्णनिर्मितविग्रहः। उलूखलमुखः सिद्ध संस्तुतः परमेश्वरः। श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः। सुशर्मामितधर्मा च नारायणपरायणः। जिष्णुभर्विष्णुरोचिष्णुर्ग्रसिष्णुः स्थाणुरेव च। हरिरुद्रानुकृद्वक्ष कम्पनो भूमिकम्पनः। गुणप्रवाहः सूत्रात्मा वीतरागः स्तुतिप्रियः। नागकन्याभयध्वंसे कृतपूर्णः कपालभृत्। अनुकूलोक्षयोपायो नपायो वेदपारगः। अक्षरः पुरुषो लोक नाथत्र्यक्षः प्रभुर्दृढः। अष्टाङ्गयोगफलभूः सत्यसन्धः पुरुष्टुतः। अश्मशानस्थाननिलयः प्रेतविद्रावणक्षमः। पञ्चाक्षरपरः पञ्च मातृको रञ्जनो ध्वजः। योगनिवृन्दवन्द्यश्रेः शत्रुघ्नोऽनन्तविक्रमः। ब्रह्मचारेन्द्रियर्वपुर्धृतदण्डो दशात्मकः। अप्रपञ्चः सदाचारः शूरसेनो विदारकः। बुद्धः प्रमोदः आनन्दः सप्तजिह्वपतिर्धरः। नवद्वारपुराधारः प्रत्यग्रह शामगायनः। षट्चक्रधामा स्वर्लोक भयहृन्मानदो मदः। सर्ववश्यकरः शक्ति रनन्तोऽनन्तमङ्गलः। अष्टमूर्तिधरो नेता विरूपः स्वरसुन्दरः। धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः। नन्दीप्रियः स्वतन्त्रश्च मेखलीडमरूप्रियः। लोहिताङ्गः समध्वह्निः षड् ऋतुः सर्वैश्वरः। फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः। धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोऽर्थदः। पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः। त्रिमार्गवसतिर्भीमः सर्वदुष्टनिबर्हणः। ऊर्जास्वामी जलस्वामी शूलीमाली निशाकरः। रक्ताम्बरधरो रक्तो रक्तमाल्यविभूषणः। वनमाले शुभाङ्गश्च श्वेतः श्वेताम्बरो युवा। जयो जेयपरिवारः सहस्रवदनः कविः। शाकनी डाकनी यक्ष रक्षो भूतप्रभञ्जनः। सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः। शम्भुतेजाः सार्वभौमो विष्णुभक्तः प्लवङ्गमः। चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः। सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियवर्धनः। स्मृतिबीजं सुरेशानः संसारभयनाशनः। उत्तमः श्रीपरिवारः श्रीभूरुग्रस्य कामधुक्। सदा गतिर्मातरिस्व रामपादाब्जषट्पदः। नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत्। रामदूतो लोकबन्धु रन्तरात्मा मनोरमः। श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः। रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः। पुण्यश्लोकः परानन्दः परेशप्रियसारथिः। लोकस्वामी मुक्तिदाता सर्वकारणकारणः। महाबलो महावीरः पारावारगतिर्गुरुः। तारको भगमस्त्राता स्वस्तिदाता सुमङ्गलः। समस्तलोकसाक्षी च समस्तसुरवन्दितः। सीता समेत श्रीराम पादसेवाधुरन्धरः। वाल्मीकिरुवाच इति नाम्ना सहस्रेण स्तुतो रामेण वायुभूः। उवाच तं प्रसन्नात्मा सङ्घयात्मानमव्ययम्। श्रीहनुमानुवाच ध्यानास्पदमिदं ब्रह्म मत्पुरः समुपस्थितम्। स्वामिन् कृपानिधे राम ज्ञातोऽसि कपिनामया। त्वद्ध्याननिरता लोकाः किं मां जपसि सादरम्। तवागमनहेतुश्च ज्ञातो ह्यत्र मया नघ। कर्तव्यं मम किं राम तथा ब्रूहि च राघव। इति प्रचोदितो रामः प्रहृष्टात्मेदमब्रवीत्। श्रीरामचन्द्रोवाच दुर्जयः खलु वैदेहीं गृहीत्वा कोऽपि निर्गतः। हत्वा तं निर्घृणं वीर मानय त्वं कपीश्वर। मम दास्यं कुरु सखे भव विश्वसुखङ्करः। तथा कृते त्वया वीर मम कार्यं भविष्यति। ओमित्याज्ञां तु शिरसा गृहीत्वा स कपीश्वरः। विधेयं विधिवत्तत्र चकार शिरसा स्वयम्। इदं नाम सहस्रं तु योधीते प्रत्यहं नरः। दुःखौघो नश्यते क्षिप्रं सम्पत्तिर्वर्धते चिरम्। वश्यं चतुर्विधं तस्य भवत्येव न संशयः। राजानो राजपुत्राश्च राजकीयाश्च मन्त्रिणः। त्रिकालं पठनादस्य दृश्यन्ते च त्रिपक्षतः। अश्वत्थमूले जपतां नास्ति वैरिकृतं भयम्। त्रिकालपठनादस्य सिद्धिः स्यात् करसंस्थिता। ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठेन्नरः। ऐहिकामुष्मिकांशोऽपि लभते नात्र संशयः। संग्रामे सन्निविष्टानां वैरे विद्रावणं भवेत्। ज्वरापस्मारशमनं गुल्मादिव्याधिवारणं। साम्राज्यसुखसम्पत्ति दायकं जपतां नृणां। य इदं पठते नित्यं पाठयेद्वा समाहितः। सर्वान् कामानवाप्नोति वायुपुत्रप्रसादतः। सर्वान् कामानवाप्नोति वायुपुत्रप्रसादतः। श्रीहनुमत्सहस्रनामस्तोत्रं सम्पूर्णम्।